मां अपरं तवैव आपत्सुमग्नस्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशी नैतच्छठत्वं मम भावयेथाः सुधायोग्यं तथा कुरु नारायणत्वमेवासि सर्वेषां च हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि जनपावनं ज्ञानोपासनमार्गाणां भावकृद्भावबोधकः भावार्थकृद्भावभूतो भव सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणे त्वामेव तां पुरस्कृत्य भजामि धनकाम्यया नमे त्वदन्यत्रास्ति त्वदन्यं न हि जानामि पावनं पुण्यरूपकं यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा विभो पापिनामहमेवैको दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव गोत्र जगत्पते त्वया चाहन्न सृष्टश्चेन्न स्यात्तवदयालुता आवयोनैव सृष्टश्चेदौषधस्य पृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः गोत्र पापेभ्यस्त्रातास्ते जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकञ्चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् आवाहनं न जानामि तवार्चनं पूजाविधिं न जानामि क्षम्यतां पुरुषोत्तम सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया विततं विश्वं येन तस्मै नमो नमः श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे पुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम रक्ष महेश्वरी प्रार्थना ಮಾಡಿ संपूर्ण ब्रह्मवादिनी करुणापूर्णा भववरदे मंजुळहासिनी नाट्यविलासिनी मंजुळहासिनी नाट्यविलासिनी लास्यं कुरु मम रसनाग्रे नारायण लक्ष्मी नारायण नारायण सत्यनारायण नारायण लक्ष्मी
साधोस्तित्यनुग्रहाण ॐ सुदुन्दुभेदलोरिन्द्रेण देवे दोराद्वयीयोमसेदशत्रून् आक्रन्दयबलमोजो नाथामिष्टमिहितुरिताबाधमानः अपक्रोतदुन्दुभे कृच्छनागं वितैन्द्रस्य मुष्टिरसगीडयस्व आमोरज प्रत्यावर्तयेमाक्येतुमर्दं दुर्वामहीति समस्तवर्णाश्चरन्ति नोदरोऽस्माकमिन्द्ररथिनो जयन्तु यथा भरद्वसो गौर्यं चित्पदिषितामन्त्रिणाय यत्राः एवात्महस्मत्प्रमन्ताग्रह्मः भ्रातार्यज्ञे प्रदाङ्गायुः कृतेन कृतेनत्वं तनुवस्तनुवस्त्वं कृतेन कृतेनत्वं तनुवः त्वं तनुवस्तनुवस्त्वं त्वं तनुवो वर्धयस्व वर्धयस्व तनुवस्त्वं त्वं तनुवो वर्धयस्व तनुवो वर्धयस्व वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्याः सत्या वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्याः वर्धयस्व सत्याः सत्या वर्धयस्व वर्धयस्व सत्याः सन्तु सन्तु सत्या वर्धयस्व वर्धयस्व सत्याः सन्तु सत्याः सन्तु सन्तु सत्याः सत्याः सन्तु यजमानस्य यजमानस्य सन्तु सत्याः सत्याः सन्तु यजमानस्य यजमानस्य सन्तु सन्तु यजमानस्य कामाः कामा यजमानस्य सन्तु सन्तु यजमानस्य कामाः यजमानस्य कामाः कामा यजमानस्य कामाः कामा इति कामाः शतमानं भवति शतायुः पुरुषः शतेन्द्रियायुष्येवेन्द्रियैः प्रतिष्ठति